नमः सर्वेभ्यः। मम नाम श्रीनाथः। अहम् उत्तरकेरळराज्यात् वदामि। ॐ श्रीपरमात्मने नमः। प्रतिदिनं यदा वार्तापत्रिकाम् उद्घाटयामः चेत् किं पश्यामः? विश्वे सर्वत्र धर्मस्य अधर्मस्य च परस्परं युद्धं दृश्यते। एतत् केवलम् आधुनिककाले न, किन्तु आसमन्तात् पश्यामः। त्रेतायुगे रामरावणयोः मध्ये युद्धं, द्वापरयुगे कृष्णकंसयोः मध्ये, पाण्डवकौरवयोः मध्ये च युद्धम्। कलियुगे तु भिन्नभिन्नदेशानां मध्ये युद्धम्। कदाचित् एतत् सर्वं दृष्ट्वा निराशमेव प्राप्नुमः। किमर्थं जीवनं शान्तिमयं नास्ति? किमर्थं सर्वदा युद्धं भवति? अस्य प्रश्नस्य उत्तरं भगवद्गीतायाः 4th अध्याये सुप्रसिद्धश्लोके वर्तते। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। स्वस्य जन्मनः विवरणं कुर्वन् भगवान् एतं श्लोकं वदति। सामान्यरीत्या अस्य श्लोकस्य अर्थः एवं भवति। सज्जनानां रक्षणाय, दुष्टानां दण्डनाय, धर्मस्य प्रतिष्ठापनाय च भगवान् पुनः पुनः अवतरति। त्रेतायुगे रावणस्य वधाय रामावतारं जातम्। द्वापरयुगे कंसस्य कौरवाणां च वधाय कृष्णावतारं जातम्। किन्तु आधुनिककाले प्रतिदिनम् अधर्मकार्याणि पश्यामः। किमर्थं भगवान् न अवतरति इति प्रश्नः उदेति। अत्र एव श्लोकस्य सूक्ष्मः अर्थः द्रष्टव्यः। भगवान् कदाचित् मूर्तिरूपेण, कदाचित् प्रेरणारूपेण, कदाचित् आदर्शरूपेण, कदाचित् आन्तरिकशक्तिरूपेण एवं भिन्नभिन्नरूपैः अवतरति। अपि च भगवान् केवलं बाह्ययुद्धनिमित्तं न अवतरति। अस्माकम् अन्तरङ्गे धर्मस्य विषये यदा चञ्चलबुद्धिः अङ्कुरं प्राप्नोति तदा अस्माकं मनस्सु अवतरति। सद्विषयान् बोधयति। तस्मात् वयम् अधर्मपथिषु न गच्छामः। अस्माकं मनस्सु भगवतः अवतरणं, तस्य मार्गदर्शनं च बहु मुख्यं भवति। तत् कथं साधयामः? सत्यं वद, धर्मं चर, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव इत्यादीनां नियमानां पालनं करणीयम्। तदा भगवान् मातृरूपेण, पितृरूपेण, गुरुरूपेण, मित्ररूपेण, विचार्यरूपेण च सम्भूय अस्मान् धर्मरक्षणाय प्रेरयति। धन्यवादाः। बहु उत्तमम्। उत्तमतया कथं भगवतः दर्शनं भवति अस्माकं जीवने इति सम्यक्तया निरूपितवान्। पुनरपि वयं सर्वे अभिनन्दामः। वर्धताम् अभिवर्धतां श्रीनाथः इति।